आदौ देवकी देवी गर्भजननम् गोपीगृहे वर्धनम् मायापूतनजीवितापहरणम् गोवर्धनोद्धारणम् कंसच्छेदनकौरवादिहननम् कुन्तीसुतान् पालनम् एतद्भागवतम् पुराणकथितम् श्रीकृष्णलीलामृतम्। स्वस्ति। आदौ देवकी देवी गर्भजननम् गोपीगृहे वर्धनम् मायापूतनजीवितापहरणम् गोवर्धनोद्धारणम् कंसच्छेदनकौरवादिहननम् कुन्तीसुतान् पालनम् एतद्भागवतम् पुराणकथितम् श्रीकृष्णलीलामृतम्। स्वस्ति। आधौ रामतपोवनादिगमनम् हत्वा काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् वालीनिग्रहम् समुद्रतरणम् लङ्कापुरीदाहनम् पश्चात्रावणकुम्भकर्णहरणम् आधौ रामायणादिगमनम् हत्वा काञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् वालीनिग्रहम् समुद्रतरणम् लङ्कापुरीदाहनम् पश्चात्रावणकुम्भकर्णहरणम् एतद्धि रामायणम्। सप्तर्षि स्मरणम्। कश्यपोऽत्रिभरद्वाजो विश्वामित्रोदगौतमः यमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृताः। ॐ सप्त ऋषिभ्यो नमः। सप्तर्षि स्मरणम्। कश्यपोऽत्रिभरद्वाजो विश्वामित्रोदगौतमः यमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृताः। ॐ सप्त ऋषिभ्यो नमः।